श्रीकामाख्या कवचम्। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे नित्यं श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवमोहिनी। त्रिपुराभ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु कराङ्गुलीः सुरेश्वरी। पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घोरुपरि रक्षतु। गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पदाङ्गुलीः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थिमज्जादीन् पातु देवी शवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। इदं तु परमं गुह्यं कवचं मुनिसत्तमा। कामाख्यायामयोक्तं ते सर्वरक्षाकरं परम्। अनेन कृत्वा रक्षां तु निर्भयः साधको भवेत्। न तं स्पृशेद्भयं घोरं मन्त्रसिद्धिविरोधकम्। जायते च मनः सिद्धिर्निर्विघ्नेन महामते। इदं यो धारयेत् कण्ठे बाही वा कवचं महत्। अव्याहताज्ञः स भवेत् सर्वविद्याविशारदः। सर्वत्र लभते सौख्यं मङ्गलं तु दिने दिने। यः पठेत् प्रयतो भूत्वा कवचं चेदमद्भुतं स देव्याः दवीं याते सत्यं सत्यं न संशयः। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे नित्यं श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवमोहिनी। त्रिपुराभ्रूयुगे पातु। शर्वाणी पातु नासिकाम्। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु कराङ्गुलीः सुरेश्वरी। पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घोरुपरि रक्षतु। गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पदाङ्गुलीः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थिमज्जादीन् पातु देवी शवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। इदं तु परमं गुह्यं कवचं मुनिसत्तमा। कामाख्यायामयोक्तं ते सर्वरक्षाकरं परम्। अनेन कृत्वा रक्षां तु निर्भयः साधको भवेत्। न तं स्पृशेद्भयं घोरं मन्त्रसिद्धिविरोधकम्। जायते च मनः सिद्धिर्निर्विघ्नेन महामते। इदं यो धारयेत् कण्ठे बाही वा कवचं महात्। अव्याहताज्ञः स भवेत् सर्वविद्याविशारदः। सर्वत्र लभते सौख्यं मङ्गलं तु दिने दिने। यः पठेत् प्रयतो भूत्वा कवचं चेदमद्भुतं स देव्याः दवीं याते सत्यं सत्यं न संशयः। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे नित्यं श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवमोहिनी। त्रिपुराभ्रूयुगे पातु शर्वाणी पातु नासिकाम्। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु कराङ्गुलीः सुरेश्वरी। पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घोरुपरि रक्षतु। गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पदाङ्गुलीः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थिमज्जादीन् पातु देवी शवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। इदं तु परमं गुह्यं कवचं मुनिसत्तमा कामाख्यायामयोक्तं ते सर्वरक्षाकरं परम्। अनेन कृत्वा रक्षां तु निर्भयः साधको भवेत् न तं स्पृशेत् भयं घोरं मन्त्रसिद्धिविरोधकम्। जायते च मनः सिद्धिर्निर्विघ्नेन महामते। इदं यो धारयेत् कण्ठे बाही वा कवचं महात् अव्याहताज्ञः स भवेत् सर्वविद्याविशारदः। सर्वत्र लभते सौख्यं मङ्गलं तु दिने दिने। यः पठेत् प्रयतो भूत्वा कवचं चेदमद्भुतं स देव्याः दवीं याते सत्यं सत्यं न संशयः। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे नित्यं श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवमोहिनी। त्रिपुराभ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु कराङ्गुलीः सुरेश्वरी। पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घोरुपरि रक्षतु। गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पदाङ्गुलीः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थिमज्जादीन् पातु देवी शवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। इदं तु परमं गुह्यं कवचं मुनिसत्तमा कामाख्यायामयोक्तं ते सर्वरक्षाकरं परम्। अनेन कृत्वा रक्षां तु निर्भयः साधको भवेत् न तं स्पृशेत् भयं घोरं मन्त्रसिद्धिविरोधकम्। जायते च मनः सिद्धिर्निर्विघ्नेन महामते। इदं यो धारयेत् कण्ठे बाही वा कवचं महात्। अव्याहताज्ञः स भवेत् सर्वविद्याविशारदः। सर्वत्र लभते सौख्यं मङ्गलं तु दिने दिने। यः पठेत् प्रयतो भूत्वा कवचं चेदमद्भुतं स देव्याः दवीं याते सत्यं सत्यं न संशयः। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशे पातु याम्यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे नित्यं श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवमोहिनी। त्रिपुराभ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु कराङ्गुलीः सुरेश्वरी। पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घोरुपरि रक्षतु। गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पदाङ्गुलीः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थिमज्जादीन् पातु देवी शवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। इदं तु परमं गुह्यं कवचं मुनिसत्तमा। कामाख्यायामयोक्तं ते सर्वरक्षाकरं परम्। अनेन कृत्वा रक्षां तु निर्भयः साधको भवेत्। न तं स्पृशेद्भयं घोरं मन्त्रसिद्धिविरोधकम्। जायते च मनः सिद्धिर्निर्विघ्नेन महामते। इदं यो धारयेत् कण्ठे बाही वा कवचं महात्। अव्याहताज्ञः स भवेत् सर्वविद्याविशारदः। सर्वत्र लभते सौख्यं मङ्गलं तु दिने दिने। यः पठेत् प्रयतो भूत्वा कवचं चेदमद्भुतं स देव्याः दवीं याते सत्यं सत्यं न संशयः। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशे पातु याम्यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे नित्यं श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवमोहिनी। त्रिपुरा भ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु कराङ्गुलीः सुरेश्वरी। पृष्ठतः पातु भीमास्या कठ्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घोरुपरि रक्षतु। गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पदाङ्गुलीः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थिमज्जादीन् पातु देवी शवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। इदं तु परमं गुह्यं कवचं मुनिसत्तमा। कामाख्यायामयोक्तं ते सर्वरक्षाकरं परम्। अनेन कृत्वा रक्षां तु निर्भयः साधको भवेत्। न तं स्पृशेत् भयं घोरं मन्त्रसिद्धिविरोधकम्। जायते च मनः सिद्धिर्निर्विघ्नेन महामते। इदं यो धारयेत् कण्ठे बाही वा कवचं महत्। अव्याहताज्ञः स भवेत् सर्वविद्याविशारदः। सर्वत्र लभते सौख्यं मङ्गलं तु दिने दिने। यः पठेत् प्रयतो भूत्वा कवचं चेदमद्भुतं स देव्याः दवीं याते सत्यं सत्यं न संशयः। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे नित्यं श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवमोहिनी। त्रिपुरा भ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु कराङ्गुलीः सुरेश्वरी। पृष्ठतः पातु भीमास्या कठ्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घोरुपरिरक्षतु। गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पदाङ्गुलीः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थिमज्जादीन् पातु देवी शवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। इदं तु परमं गुह्यं कवचं मुनिसत्तमा कामाख्यायामयोक्तं ते सर्वरक्षाकरं परम्। अनेन कृत्वा रक्षां तु निर्भयः साधको भवेत्। न तं स्पृशेत् भयं घोरं मन्त्रसिद्धिविरोधकम्। जायते च मनः सिद्धिर्निर्विघ्नेन महामते। इदं यो धारयेत् कण्ठे बाही वा कवचं महत्। अव्याहताज्ञः स भवेत् सर्वविद्याविशारदः। सर्वत्र लभते सौख्यं मङ्गलं तु दिने दिने। यः पठेत् प्रयतो भूत्वा कवचं चेदमद्भुतं स देव्याः दवीं याते सत्यं सत्यं न संशयः। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशे पातु याम्यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे नित्यं श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवमोहिनी। त्रिपुराभ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु कराङ्गुलीः सुरेश्वरी। पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घोरुपरिरक्षतु। गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पदाङ्गुलीः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थिमज्जादीन् पातु देवी शवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। इदं तु परमं गुह्यं कवचं मुनिसत्तमा। कामाख्यायामयोक्तं ते सर्वरक्षाकरं परम्। अनेन कृत्वा रक्षां तो निर्भयः साधको भवेत्। न तं स्पृशेद्भयं घोरं मन्त्रसिद्धिविरोधकम्। जायते च मनः सिद्धिर्निर्विघ्नेन महामते। इदं यो धारयेत् कण्ठे बाही वा कवचं महात्। अव्याहताज्ञः स भवेत् सर्वविद्याविशारदः। सर्वत्र लभते सौख्यं मङ्गलं तु दिने दिने। यः पठेत् प्रयतो भूत्वा कवचं चेदमद्भुतं स देव्याः दवीं याते सत्यं सत्यं न संशयः। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशे पातु याम्यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौबेर्यां पातु मे नित्यं श्रीविद्या बगलामुखी। ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवमोहिनी। त्रिपुराभ्रूयुगे पातु शर्वाणी पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा ललनभीषणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहु महाभुजा पातु कराङ्गुलीः सुरेश्वरी। पृष्ठतः पातु भीमास्या कठ्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घोरुपरि रक्षतु। गुदं मुष्कं च मेढ्रं च नाभिं च सुरसुन्दरी। पदाङ्गुलीः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थिमज्जादीन् पातु देवी शवासना। महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। इदं तु परमं गुह्यं कवचं मुनिसत्तमा। कामाख्यायामयोक्तं ते सर्वरक्षाकरं परम्। अनेन कृत्वा रक्षां तु निर्भयः साधको भवेत्। न तं स्पृशेद्भयं घोरं मन्त्रसिद्धिविरोधकम्। जायते च मनः सिद्धिर्निर्विघ्नेन महामते। इदं यो धारयेत् कण्ठे बाही वा कवचं महात्। अव्याहताज्ञः स भवेत् सर्वविद्याविशारदः। सर्वत्र लभते सौख्यं मङ्गलं तु दिने दिने। यः पठेत् प्रयतो भूत्वा कवचं चेदमद्भुतं स देव्याः दवीं याते सत्यं सत्यं न संशयः। श्रीकामाख्या कवचं श्रीकामाख्या देव्यार्पणमस्तु। ॐ श्रीकामाख्यायै नमः।